ം പരമസുഖദം കേലം ജ്ഞാനമൂർത്തിഗനസദം തലക്ഷ്യം एकं नित्यं विमलमचलं सर्वधिसाक्षीभूतं भावातीतं त्रिगुणरहितं नमामि सद्गुरुम् परमहंसः तेजचन्द्रस्य विषये वदन्नस्ति श्रीरामकृष्णः मणिं मम विषये सः किं वदति इति पृष्ट्वा ज्ञानी इति वदति वा उत अन्यत् किमपि वदति वा इति जानीहि सः अतीवमितभाषी इति मया श्रुतमस्ति गोपालं पश्य तेजचन्द्रं शनिवासरेषु मङ्गलवासरेषु च अत्र आगन्तुं वद मणिं साधु अहम् एकवारं शालाम् आगत्य नारायणं पश्यामि परमहंसः नारायणं द्रष्टुं शालामेव आगन्तुम् इष्टवान् अस्ति किल आश्चर्यम् इति मास्तरः भावितवान् सः परमहंसम् अवदत् भवान् आगत्य मम गृहे एव उपविष्टवान् भवतु तत् पर्याप्तम् इति श्रीरामकृष्णः केवलं तं द्रष्टुम् इति न उत्तमप्रवृत्तिमन्तः अन्ये बालकाः केपि सन्ति वा इति द्रष्टव्यम् इति मम अपरः एकः उद्देशः अपि अस्ति मणिः अवश्यमागच्छतु अन्ये शालां द्रष्टुं तत्र आगच्छन्ति तथा भवानपि आगच्छतु परमहंसः हुक्कां सेवमानः अस्ति मणिगोपालौ रात्रिभोजनं समापितवन्तौ तौ वाद्यशालायां शयितुं चिन्तयन्तौ स्तः मणिः पुनः श्रीरामकृष्णस्य समीपे अधः उपविष्टवान् श्रीरामकृष्णः मणिम् वाद्यशालायां घटादयः स्युः अत्रैव अस्मिन् प्रकोष्ठे एव संविश मणिः अस्तु रात्रौ उपसार्धदशवादनं स्यात् परमहंसः स्वस्य लघुमञ्चे उपधानम् अवलम्ब्य संविष्टवानस्ति मणिः स्थण्डिले उपविष्टवानस्ति परमहंसः तेन साकं सम्भाषमाणः अस्ति भित्तेः समीपे एकस्मिन् पीठे दीपः ज्वलन्नस्ति श्रीरामकृष्णः मणिम् मम पादयोः किञ्चित् वेदना अस्ति तौ किञ्चित् मृदु अभिमर्शय